श्री घटिकाचल हनुमत स्तोत्रम्। शंख चक्रधरं देवं घटिकाचलवासिनम् योगारूढं याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारम् चतुर्बाहुविराजितम् दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजम्। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितम् लङ्घिताब्धिं रामदूतं नमामि सततं हरिम्। दैत्यानां नाशनार्थाय महाकायधरं विभुम् गदाधरकरो यस्तं वन्देऽहं मारुतात्मजम्। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितम् वाञ्छन्तं ब्रह्मपदवीम् नमामि कपिनायकम्। बालादित्यवपुष्कं च सागरोत्तारकारकम् समीरवेगं देवेशं वन्देऽहमितविक्रमम्। पद्मरागारुणमणि शोभितं कामरूपिणम् पारिजाततरुस्थं च वन्देऽहं वनचारिणम्। रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा। देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः। तस्याभीष्टं ददत्यासु रामभक्तो महाबलः। शंखचक्रधरं देवं घटिकाचलवासिनम् योगारूढं याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितम् दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजम्। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितम् लङ्घिताब्धिं रामदूतं नमामि सततं हरिम्। दैत्यानां नाशनार्थाय महाकायधरं विभुम् गदाधरकरो यस्तं वन्देऽहं मारुतात्मजम्। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितम् वाञ्छन्तं ब्रह्मपदवीम् नमामि कपिनायकम्। बालादित्यवपुष्कं च सागरोत्तारकारकम् समीरवेगं देवेशं वन्देऽहमितविक्रमम्। पद्मरागारुणमणि शोभितं कामरूपिणम् पारिजाततरुस्थं च वन्देऽहं वनचारिणम्। रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा। देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं
प्रातः काले द्विजोत्तमः तस्याभीष्टं ददत्यासु रामभक्तो महाबलः शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं याञ्जनेयं वायुपुत्रं नमाम्यहम् भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितम् दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजम् कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितम् लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजम् नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितम् वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकम् बालादित्यवपुष्कं च सागरोत्तारकारकम् समीरवेगं देवेशं वन्देऽहमितविक्रमम् पद्मरागारुणमणि शोभितं कामरूपिणम् पारिजाततरुस्थं च वन्देऽहं वनचारिणम् रामदूतनमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददत्यासु रामभक्तो महाबलः शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं याञ्जनेयं वायुपुत्रं नमाम्यहम् भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितम् दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजम् कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितम् लङ्घिताब्धिं रामदूतं नमामि सततं हरिं दैत्यानां नाशनार्थाय महाकायधरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजम् नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितम् वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकम् बालादित्यवपुष्कं च सागरोत्तारकारकम् समीरवेगं देवेशं वन्देऽहमितविक्रमम् पद्मरागारुणमणि शोभितं कामरूपिणम् पारिजाततरुस्थं च वन्देऽहं वनचारिणम् रामदूतनमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्
इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददत्यासु रामभक्तो महाबलः शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं याञ्जनेयं वायुपुत्रं नमाम्यहम् भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितम् दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजम् कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितम् लङ्घिताब्धिं रामदूतं नमामि सततं हरिम् दैत्यानां नाशनार्थाय महाकायधरं विभुम् गदाधरकरो यस्तं वन्देऽहं मारुतात्मजम् नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितम् वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकम् बालादित्यवपुष्कं च सागरोत्तारकारकम् समीरवेगं देवेशं वन्देऽहमितविक्रमम् पद्मरागारुणमणि शोभितं कामरूपिणम् पारिजाततरुस्थं च वन्देऽहं वनचारिणम् रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददत्यासु रामभक्तो महाबलः शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं याञ्जनेयं वायुपुत्रं नमाम्यहम् भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितम् दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजम् कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितम् लङ्घिताब्धिं रामदूतं नमामि सततं हरिम् दैत्यानां नाशनार्थाय महाकायधरं विभुम् गदाधरकरो यस्तं वन्देऽहं मारुतात्मजम् नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितम् वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकम् बालादित्यवपुष्कं च सागरोत्तारकारकम् समीरवेगं देवेशं वन्देऽहमितविक्रमम् पद्मरागारुणमणि शोभितं कामरूपिणम् पारिजाततरुस्थं च वन्देऽहं वनचारिणम् रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं
पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददत्यासु रामभक्तो महाबलः शङ्खचक्रधरं देवं घटिकाचलवासिनम् योगारूढं याञ्जनेयं वायुपुत्रं नमाम्यहम् भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितम् दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजम् कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितम् लङ्घिताब्धिं रामदूतं नमामि सततं हरिम् दैत्यानां नाशनार्थाय महाकायधरं विभुम् गदाधरकरो यस्तं वन्देऽहं मारुतात्मजम् नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितम् वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकम् बालादित्यवपुष्कं च सागरोत्तारकारकम् समीरवेगं देवेशं वन्देऽहमितविक्रमम् पद्मरागारुणमणि शोभितं कामरूपिणम् पारिजाततरुस्थं च वन्देऽहं वनचारिणम् रामदूतनमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददत्यासु रामभक्तो महाबलः शङ्खचक्रधरं देवं घटिकाचलवासिनम् योगारूढं याञ्जनेयं वायुपुत्रं नमाम्यहम् भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितम् दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजम् कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितम् लङ्घिताब्धिं रामदूतं नमामि सततं हरिम् दैत्यानां नाशनार्थाय महाकायधरं विभुम् गदाधरकरो यस्तं वन्देऽहं मारुतात्मजम् नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितम् वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकम् बालादित्यवपुष्कं च सागरोत्तारकारकम् समीरवेगं देवेशं वन्देऽहमितविक्रमम् पद्मरागारुणमणि शोभितं कामरूपिणम् पारिजाततरुस्थं च वन्देऽहं वनचारिणम् रामदूतनमस्तुभ्यं पादपद्मार्चनं सदा
देहि मे वाञ्छितफलम् पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः। तस्याभीष्टं ददत्यासु रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनम् योगारूढं याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितम् दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजम्। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितम् लङ्घिताब्धिं रामदूतं नमामि सततं हरिम्। दैत्यानां नाशनार्थाय महाकायधरं विभुम् गदाधरकरो यस्तं वन्देऽहं मारुतात्मजम्। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितम् वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकम्। बालादित्यवपुष्कं च सागरोत्तारकारकम् समीरवेगं देवेशं वन्देऽहमितविक्रमम्। पद्मरागारुणमणि शोभितं कामरूपिणम् पारिजाततरुस्थं च वन्देऽहं वनचारिणम्। रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा। देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः। तस्याभीष्टं ददत्यासु रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनम् योगारूढं याञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितम् दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजम्। कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितम् लङ्घिताब्धिं रामदूतं नमामि सततं हरिम्। दैत्यानां नाशनार्थाय महाकायधरं विभुम् गदाधरकरो यस्तं वन्देऽहं मारुतात्मजम्। नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितम् वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकम्। बालादित्यवपुष्कं च सागरोत्तारकारकम् समीरवेगं देवेशं वन्देऽहमितविक्रमम्। पद्मरागारुणमणि शोभितं कामरूपिणम् पारिजाततरुस्थं च वन्देऽहं वनचारिणम्। रामदूत नमस्तुभ्यं
पादपद्मार्चनं सदा देहि मे वाञ्छितफलम् पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददत्यासु रामभक्तो महाबलः शङ्खचक्रधरं देवं घटिकाचलवासिनम् योगारूढं याञ्जनेयं वायुपुत्रं नमाम्यहम् भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितम् दिवाकरद्युतिनिभं वन्देऽहं पवनात्मजम् कौपीनमेखलासूत्रं स्वर्णकुण्डलमण्डितम् लङ्घिताब्धिं रामदूतं नमामि सततं हरिम् दैत्यानां नाशनार्थाय महाकायधरं विभुम् गदाधरकरो यस्तं वन्देऽहं मारुतात्मजम् नृसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितम् वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकम् बालादित्यवपुष्कं च सागरोत्तारकारकम् समीरवेगं देवेशं वन्देऽहमितविक्रमम् पद्मरागारुणमणि शोभितं कामरूपिणम् पारिजाततरुस्थं च वन्देऽहं वनचारिणम् रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलम् पुत्रपौत्रप्रवर्धनम् इदं स्तोत्रं पठे नित्यं प्रातः काले द्विजोत्तमः तस्याभीष्टं ददत्यासु रामभक्तो महाबलः इति श्री घटिकाचल हनुमत स्तोत्रम् श्री हनुमतार्पणमस्तु। ओम श्री हनुमद्देवाय नमः।